अभिवादये अहमस्मि नारायण दत्तमिश्रः। अत्र भवतां स्वागतम् एतस्मिन् डीडी न्यूज़ वार्ता प्रसारणे। आदौ प्रमुखाः वार्ताः। प्रधानमन्त्री नरेन्द्र मोदी क्रोएशिया देशस्य यात्रायाः अनन्तरं स्वदेशं प्रति प्रस्थितः। प्रधानमन्त्री क्रोएशिया यात्राम् ऐतिहासिकीं संसूचितवान्। असौ उक्तवान् मैत्र्याः व्यापकसहयोगस्य च नूतनाध्यायः देशद्वयमध्ये अस्ति समारब्धः। क्रोएशिया यात्राक्रमे प्रधानमन्त्री नरेन्द्र मोदी आतंकवादं मानवतायाः शत्रुत्वेन ख्यापितवान्। आतंकवादं विरुध्य क्रोएशिया देशीयं समर्थनम् आलक्ष्य तावत् प्रकटितवान् असौ आभारभावम्। ईराने इज्रायेल देशयोः मिथः सप्तमे दिने अपि प्रक्षेपास्त्रीयम् आक्रमणं प्रवर्तमानम्। ईरान देशतः स्वनागरिकान् सुरक्षितरीत्या निष्कासनार्थं भारतपक्षतः सञ्चाल्यमानं सिन्धु इत्याख्यम् अभियानम्। संयुक्तराज्य अमेरिका देशस्य समक्षम् अवनतः भवितुं न सिद्धः ईरान देशः। नेतन्याहु इत्यसौ उक्तवान् ईरान देशीयं परमाणुप्रक्षेपास्त्रीयं सङ्कटं सर्वथा समापयेत् इज्रायेल देशः। अथ गुजरात, केरल, पश्चिम बंगाल, पंजाब इत्येतेषु पञ्चविधानसभासनेषु अद्य उपनिर्वाचनस्य अनुष्ठानं। जून मासस्य 23 दिनाङ्के परिणामाः समक्षमागच्छेयुः। राज्यसभायाः 8 आसनेभ्यः अपि अद्य भवेत् मतदानम्। साम्प्रतं वार्ताः विस्तृतीकृताः। प्रधानमन्त्री नरेन्द्र मोदी देशत्रय यात्रां सम्पूर्य स्वदेशं प्रति प्रस्थितवान्। प्रधानमन्त्री देशत्रयस्य स्वयात्रायाः अन्तिमे चरणे क्रोएशिया देशं सम्प्राप्य देशद्वयमध्ये कृषिविज्ञान, प्रविधि, सांस्कृतिकादान प्रदानादि चतुर्विषयेषु हस्ताक्षरणं विहितवान्। क्रोएशिया यात्राक्रमे प्रधानमन्त्री नरेन्द्र मोदी आतंकवादं मानवतायाः शत्रुत्वेन ख्यापितवान्। आतंकवादं विरुध्य क्रोएशिया देशीयं समर्थनमपि असौ तावत् भृशं प्रशंसितवान्। प्रधानमन्त्री स्वीयैतिहासिक यात्राक्रमे तत्र भावपूर्ण स्वागतार्थं प्रशासनं जनतां च प्रति धन्यवादवचांसि व्याहृतवान्। तेन सामाजिकान्तर्जालपटले एक्स इत्यत्र अपि लिखितं यात्रा एषा मैत्रिगत व्यापकसहयोगस्य क्रमे नवम् अध्यायं योजयति इति। इतः पूर्वं प्रधानमन्त्रिणः नरेन्द्र मोदिनः क्रोएशिया यात्राक्रमे जाग्रेब इत्यस्य सेण्ट् मार्क स्क्वेयर इत्यत्र स्थिते बेन्स्की डोरी स्थले औपचारिकं स्वागतं जातम्। देशत्रयस्य स्वमहत्त्वपूर्णयात्रायाः अन्तिमे चरणे तावत् प्रधानमन्त्रिणः मोदिनः जाग्रेब इत्यत्र मोदी मोदी इत्येवं सघोषं स्वागतम् अभवत्। क्रोएशिया नागरिकैः तावत् पारम्परिक भारतीय संगीत नृत्यादिभिः प्रधानमन्त्रिणः सहृदयं स्वागतं विहितम्। एतेन देशद्वयगता सांस्कृतिकी एकता प्रत्यक्षतः सर्वैः अनुभूता। ॐ भूर्भुवः सुवः तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात्। तत्सयोरावृणीमहे गातु यज्ञाय गातु यज्ञपतये दैवी स्वस्तिरस्तु नः स्वस्तिर्मानुषेभ्यः ऊर्ध्वं जिगातु भेषजं शन्नो अस्तु द्विपदे शं चतुष्पदे। इतः पश्चात् क्रोएशिया देशस्य प्रधानमन्त्रिणा आन्द्रेज प्लेन्कोविच इत्येतेन प्रधानमन्त्रिणः नरेन्द्र मोदिनः सम्माने रात्रिभोजस्य आयोजनं विहितम्। एतस्मिन् क्रमे प्रधानमन्त्री नरेन्द्र मोदी देशद्वयगतसम्बन्धार्थं स्वयात्रां नवाध्यायत्वेन निरूपितवान्। हमने बहुत से ऐसे महत्वपूर्ण निर्णय लिए हैं जो भारत और क्रोएशिया की साझेदारी को और मजबूत करेंगे और नए क्षेत्रों में मिलकर काम करने के रास्ते खोलेंगे। आइए हम सब मिलकर प्रधानमंत्री जी के उत्तम स्वास्थ्य के लिए
हमारे दोनों देशों के बीच घनिष्ठ मित्रता को और सुदृढ़ करने के लिए और हमारे लोगों की निरंतर प्रगति और समृद्धि के लिए शुभकामनाएं व्यक्त करें। क्रोएशिया देशस्य प्रधानमन्त्री आन्द्रेज प्लेन्कोविच इत्यसौ अपि तावत् प्रधानमन्त्रिणः नरेन्द्रमोदिनः नेतृत्वं भृशं श्लाघितवान्। Today, India stands at the vanguard of global progress, guided by a bold and inclusive vision for development, sustainability, and technical innovation. Under your dynamic leadership, India has emerged as a strong advocate for the global South and a powerful voice on the international stage. Your successful hosting of 2023 G20 Summit, as well as the upcoming Global Artificial Intelligence Summit, which is due February next year, are shining examples of this global leadership. Croatia commends your enduring efforts to promote peace, foster cooperation, and advance human progress both within India and far beyond your borders. क्रोएशिया देशस्य स्वयात्रायाः पूर्वं प्रधानमन्त्रिणः नरेन्द्रमोदिनः कैनेडा यात्रा अपि भव्या असिद्ध्यत्, यत्र G7 इत्याख्ये शिखरसम्मेलने ऊर्जा, सुरक्षा, प्रविधि, नवाचारादि वैश्विकसन्दर्भेषु गहना सार्था च चर्चा जाता। प्रधानमन्त्री मोदी तत्र शीर्ष नेतृवृन्दं सम्मिल्य अनेकद्विपक्षस्तरीयसम्बन्धेषु तत्र चर्चां विहितवान्। प्रधानमन्त्रिणा मोदिना तावत् तत्र कैनेडा देशस्य प्रधानमन्त्रिणा मार्क कार्नी इत्येतेन सह अपि सार्थकं द्विपक्षस्तरीयं समुपवेशनं विहितम्। भारतीय नौसैन्यशक्तिः बुधवासरे तदा अभिवृद्धा यदा अर्णाला इत्याख्यः युद्धपोतः भारतीय नौसेनायां सम्मिलितः जातः। वस्तुतः अर्णाला इत्यसौ भारतीय नौसेनायाः प्रथमः जलगतपोतावरोधकः युद्धपोतः अस्ति। Hull mounted sonar, underwater acoustic system, variable depth sonar, torpedo इत्येतेषाम् अत्याधुनिकानां प्रविधीनाम् अत्र प्रयोगः अस्ति। शत्रुः प्रत्येकं जलगतपोतस्य अभिज्ञानं तत्प्रहारनिरसनं च कर्तुम् एषः सर्वथा सिद्धः अस्ति। एषा परियोजना भारतस्य आत्मनिर्भररक्षापरस्य अभियानस्य प्रमाणभूता अस्ति। एतेन न केवलं नौसेनायाः शक्तिः वर्धेत अपितु वैदेशिकनिर्भरता अपि न्यूना भवेत्। अर्णाला युद्धपोतस्य नौसेनायां सम्मेलनेन भारतस्य समरगता शक्तिः अथ हिन्दमहासागरक्षेत्रे तदीया भूमिका इतोपि सुदृढा भविष्यति इति अवधातव्यम्। देशस्य समुद्रतटं निकषा शत्रूणां पोतेभ्यः साक्षात् कालरूपः INS अर्णाला इत्याख्यः युद्धपोतः भारतीय नौसेनायां सम्मिलितः अभवत्। एषः समारोहः विशाखापत्तनम् इत्यत्र स्थिते नौसेनायाः पोतसमुद्धाराश्रयणस्थले आयोजितः। समारोहे तावत् रक्षाप्रमुखः जनरल अनिल चौहान इत्यसौ उपस्थितः आसीत्। एतस्मिन् अवसरे असौ उक्तवान् यत् INS अर्णाला इत्याख्यः युद्धपोतः समुद्रे निरीक्षणार्थम् अथ शत्रुवीक्षणार्थं महत्त्वपूर्णः सिद्ध्येत् इति। साहित्य अकादम्या एषमः युवपुरस्कारस्य अथ बालसाहित्यपुरस्कारस्य च सहैव घोषणा कृता। युवपुरस्कारः तावत् डोगरी भाषायाम् एतस्मिन् क्रमेण प्रादीयत। परं बालसाहित्यपुरस्कारः तु 24 भाषासु प्रादीयत, यत्र संस्कृतभाषायाः अपि समावेशः अस्ति। तावत् संस्कृतभाषाम् आश्रित्य युवपुरस्कारः डॉक्टर धीरज कुमार पाण्डेयाय तस्य कृतिं पारिभाषिकशब्दस्वारस्यमाधृत्य प्रादीयत। अथ बालसाहित्यपुरस्कारः तु डॉक्टर प्रीति पुजारा इत्येतस्यै तस्याः कृतिं बालविश्वमालक्ष्य प्रादीयत। ध्यातव्यमस्ति यत् सम्प्रति पुरस्कारयोः एतयोः घोषणा एव जाता। पुरस्कारप्रदानकार्यक्रमः तु अचिराद् अनुष्ठितः स्यात्। शिक्षा क्षेत्रे विख्यातमस्ति संस्कृतभारती संघटनम्। प्रतिगृहं प्रतिजनं च संस्कृतभाषां प्रापयितुं प्रायः 40 प्रयासरतमस्ति संघटनमेतत्। संस्कृतभाषाशिक्षणाय संस्कृतभारती संघटनं विविधानुपक्रमान् सञ्चालयति। एतस्मिन्नेव क्रमे 12 दिवसीयस्य क्षेत्रप्रशिक्षणवर्गस्य
समारोपकार्यक्रमः दिल्ल्याः मयूरविहारस्थितस्य ASN वरिष्ठमाध्यमिके विद्यालये सम्पन्नः। जम्मू कश्मीर, हरियाणा, हिमाचल प्रदेश, पञ्जाब, दिल्ली इत्येतेषां प्रान्तानां 57,अधिकैकशत संख्याकाः शिक्षार्थिनः एतस्मिन् प्रशिक्षणवर्गे सहभागितां वहितवन्तः। वर्गे मुख्यातिथिरूपेण दिल्ली प्रशासनस्य शिक्षामन्त्री आशीष सूदः अपि समुपस्थितः आसीत्। स्वीयभाषणक्रमे संस्कृतभाषायाः आवश्यकतां महत्तां च असौ ख्यापितवान्। भारतीयज्ञानपरम्परा विषये प्रशासनस्य प्रतिबद्धताम् अपि युगपदसौ विज्ञापितवान्। ये संस्कृत केवल एक भाषा नहीं, भारतीय ज्ञान, विज्ञान, साहित्य, परंपरा, संस्कृति की मूल धारा है, उसकी संवाहक है। संस्कृत देव भाषा है, यानी देवताओं की भाषा है, और आप सब देवी देवता हैं क्योंकि आप संस्कृत में बातें करते हैं, आप संस्कृत में वार्तालाप करते हैं। हमारे वेद, हमारे उपनिषद, रामायण, महाभारत, योग सूत्र, नाट्य शास्त्र, चरक संहिता, अर्थशास्त्र, इन सभी महान ग्रंथों में जो ज्ञान निहित है वह आज भी प्रासंगिक है। इससे जीवन विज्ञान, चिकित्सा, राजनीति, अनेक क्षेत्रों के ऐसे सूत्र मिलते हैं जिनकी उपयोगिता आज भी है, और ये सब संस्कृत में है। हम भी दिल्ली सरकार में संगठन के मूल विचार से प्रेरणा लेते हुए 100 डॉक्टर अब्दुल कलाम लैंग्वेज लैब्स चलाने वाले हैं, जिसमें अन्य भाषाओं के साथ AI के माध्यम से संस्कृत सिखाने का प्रयास हम करने वाले हैं। इसी सत्र में एतस्य समापनकार्यक्रमस्य अध्यक्षं निरवहत् उत्तरक्षेत्रस्य अध्यक्षः प्रोफेसर यशवीर सिंहः। सारस्वतातिथिरूपेण ASN वरिष्ठमाध्यमिकविद्यालयस्य प्रबन्धनिदेशकः राजीवनयन लूथरा इत्यसौ उपस्थितः। मुख्यवक्तृरूपेण च संस्कृतभारत्याः अखिलभारतप्रशिक्षणप्रमुखः श्रीरामः कार्यक्रमे संस्कृतभारती कार्यं ख्यापयन् उपस्थितान् शिक्षार्थिनः तत्र सम्प्रेरितवान्। उत्साहं दृष्ट्वा सर्वत्रापि अस्य प्रसारः भविष्यति। अतः अस्मिन् अत्यन्तम् उत्तमकालघट्टे वयं यदा कार्यं कुर्मः तदा अस्माकं सक्रियतायाः बहु आवश्यकता अस्ति। वयं सम्भूय योजनापूर्वकं मिलित्वा निरन्तरं कार्यं यदा कुर्मः तदा अग्रे संस्कृतकार्यस्य वर्धनं भविष्यति। तेन सह अस्माकं सर्वेषां भाषास्तरवर्धनम्। अधुना अहं यत्किञ्चित् वदामि कदाचित् दोषाः भवन्ति, भवन्तु नाम, परन्तु सर्वदा दोषाः न भवेयुः। अस्माकं भाषा शुद्धा भवेत्, भाषा परिष्कृता भवेत्, अस्माकं स्वाध्यायः भवेत्, अस्माकम् अध्ययनमपि भवेत्, अस्माकं क्रियाशीलता, एतत् उभयमपि यदा भवति तदा पश्यतु कार्यस्य कीदृशः विकासः अस्माकं भविष्यति। एतस्मिन् कार्यक्रमे शिक्षार्थिषु अपि महान् उत्साहः दृष्टिङ्गतः। सर्वे अपि स्वस्वक्षेत्राणि गत्वा सम्भाषणशिबिरमाध्यमेन लोके संस्कृतप्रसारं करिष्यन्ते इति प्रतिज्ञामपि स्वीकृतवन्तः। प्रशिक्षकाः अपि सविश्वासं छात्रभावान् उपस्थापितवन्तः। यदा अहम् इतः स्वक्षेत्रं गमिष्यामि अहं तत्र संस्कृतशिबिराणि चालिष्यामि च संस्कृतस्य कार्यं करिष्यामि। जयतु संस्कृतं, जयतु भारतम्। अहम् अस्मिन् क्षेत्रप्रशिक्षणवर्गम् आगतवान्। अद्य अहं बहु किमपि शिक्षितवान्। ये प्रशिक्षार्थिनः अत्र आगत्य प्रशिक्षणं प्राप्तवन्तः तेषु अत्यन्तम् उत्साहः, सम्यक् रूपेण अत्र शिक्षणाभ्यासं प्राप्य सर्वेपि सङ्कल्पबद्धाः सन्ति यत् वयं स्वस्वप्रान्तं प्रति गत्वा संस्कृतभाषायाः प्रचारं प्रसारं कुर्मः, संस्कृतशिबिराणि चालयामः, संघटनस्य मनोभावेन कार्याणि कुर्मः इति उत्साहवन्तः सन्ति सर्वेपि। एतद्धि वार्ता संस्करणम् अधुना सम्पद्यते। अभिनववार्ताभिः सह पुनः उपस्थास्यामः। तावत् शुभं भूयात्।